श्रीमद् वाल्मीकि रामायणं किष्किंधाकांडं पंचविंशः सर्गः। रामः सुग्रीवादेन समाश्वासयति, लक्ष्मणो वाली संस्करणार्थं काष्ठाद्यानयनाय सुग्रीवं नियोज्यांगदं शिबिकानयनाय प्रेषयति। सुग्रीव गृहीत रामाज्ञाः सुग्रीवादयः आनीत वाहने वालिनम् आरोप्य गिरिनदीं प्राप्ताः सैकते शिबिकाम् अवरोप्य चितां निर्ममुः। उत्संगे शिर आरोप्य वालिनं शोचन्तीं तारां वानर्य आश्वासयन्ति। अंगदो वालिनः कायं चितायाम् आरोप्य संस्करोति। समापित संस्कारास्ते वालिनो जलमासिच्य रामान्तिकमीयुः। ससुग्रीवं च तारां च सांगदं सह लक्ष्मणः समानशोकः काकुत्स्थः सान्त्वयिन्निदमब्रवीत्। न शोक परितापेन श्रेयसा युज्यते मृतः। यदत्रानन्तरं कार्यं तत्समादातुमर्हत। लोकवृत्तमनुष्ठेयं कृतं वो बाष्पमोक्षणं। न कालादुत्तरं किञ्चित् परं कर्म उपासितुम्। नियतिः कारणं लोके नियतिः कर्म साधनं। नियतिः सर्वभूतानां नियोगो गोष्विह कारणं। न कर्ता कस्यचित् कश्चिन् नियोगेनापि चेश्वरः। स्वभावे वर्तते लोकस्तस्य कालः परायणं। न कालः कालमत्येति न कालः परिहीयते। स्वभावं च समासाद्य न किञ्चिदति वर्तते। न कालस्यास्ति बन्धुत्वं न हेतुर्न पराक्रमः। न मित्रजातिसम्बन्धः कारणं नात्मनो वशः। किं तु कालपरिणामो द्रष्टव्यः साधु पश्यत। धर्मश्चार्थस्य कामश्च कालक्रमसमाहिताः। इतः स्वां प्रकृतिं वाली गतः प्राप्तः क्रियाफलं। सामदानार्थसंयोगैः पवित्रं प्लवगेश्वरः। स्वधर्मस्य च संयोगाज्जितस्तेन महात्मना। स्वर्गः परिगृहीतश्च प्राणान् परिरक्षताम्। एषा वै नियतिश्रेष्ठा यां गतो हरियूतपः। तदलं परितापेन प्राप्तकालमुपास्यताम्। वचनान्ते तु रामस्य लक्ष्मणः परवीरः। अवदत् प्रश्रितं वाक्यं सुग्रीवं गतचेतसं। गुरुत्व त्वमस्य सुग्रीव प्रेतकार्यमनन्तरं। ताराङ्गताभ्यां सहितो वालिनो दहनं प्रति। समाज्ञापय काष्ठानि शुष्कानि च बहूनि च चन्दनानि च दिव्यानि वालिसंस्कारकारणात्। समाश्वासय दीनं त्वमङ्गदं दीनचेतसं। मा भूर्बालिश बुद्धिस्त्वं त्वदीनमहिमिदं पुरम्। अङ्गदसत्त्वानयेन्माल्यं वस्त्राणि विविधानि च। घृतं तैलमतो गन्धान् पश्चात्र समनन्तरम्। त्वं तारशिबिकां शीघ्रम् आदाय गच्छ सम्भ्रमात्। त्वरा गुणवती युक्ता हस्मिन् काले विशेषतः। सज्जी भवन्तु प्लवगाः शिबिका वाहनोचिताः। समर्था बलिनश्चैव निर्हरिष्यन्ति वालिनम्। एवमुक्त्वा तु सुग्रीवं सुमित्रानन्दवर्धनः। तस्थो भ्रातृसमीपस्थो लक्ष्मणः परवीरः। लक्ष्मणस्य वच श्रुत्वा रामः सम्भ्रान्तमानसः। प्रविवेश गुहां शीघ्रं शिबिकासक्तमानसः। आदाय शिबिकां तारः स तु पर्याप तत्पुनः। वानरैरुह्यमानां तां शूरैरुद्वहनोचितैः। दिव्यां भद्रासनयुतां शिबिकां स्यन्दनोपमां। पक्षिकर्मभिराचित्रां द्रुमकर्म विभूषिताम्। आचितां चित्रपत्तीभिः मुनिश् सुनिश्
सुनिविष्टां समन्ततः विमानमिव सिद्धानां जालवातायनासुतां यानायुतां सुनिमु युक्तां विशालां च सुकृतां शिल्पभिष्कृतां दारुपवर्तकोपेतां चारुकर्परिष्कृतां चारुकर्म परिष्कृतां वराभरण हारैश्च चित्रमाल्योपशोभितां गुहागहन सञ्छन्नां रक्तचन्दन भूषितां पुष्पाढ्यैः समभिच्छन्नां पद्ममालाभिरेव च तरुणादित्यवर्णाभिर् ब्राजमानाभिरावृतां ईदृशीं शिबिकां दृष्ट्वा रामो लक्ष्मणमब्रवीत् क्षिप्रं विनीयतां वाली प्रेतक कार्यं विधीयतां ततो वालिनमुद्यम्य सुग्रीवशिबिकां तदा आरोपयत विक्रोशन्नङ्गदेन सहैव तु आरोप्य शिबिकां चैव वालिनं गतजीवितम् अलङ्कारैश्च विविधैः माल्यैर्वस्त्रैश्च भूषितम् आज्ञापयत्तदा राजा सुग्रीवप्लवगेश्वरः देह और्वदेहिकमार्त्यस्य क्रियमतामनुकूलतः विश्रानयन्तो रत्नानि विविधानि बहूनि च अग्रतः प्लवगायान्तु शिबिका तदनन्तरं राज्ञा मृद्धिविशेषा हि दृश्यन्ते भुवि यादृशाः तादृशैरिह कुर्वन्तु वानरा भर्तृसत्क्रियां तादृशं वालिन क्षिप्रं प्राकुर्वन्नौ वर्णौर्ध्व देहिकम् अङ्गदं परिरभ्याशु तारप्रभृतयस्तथां क्रोशन्तः प्रययुः सर्वे वानराः बान्धवाः ततः प्रणिहिताः सर्वा वानर्यो यस्य अस्य वशानुगाः चुक्रुषु वीर वीरेति भूय क्रोशान्ति ताफ्रियं तारा प्रभृतयः सर्वा वानर्यो हत बान्धवाः अनुजग्मुश्च भर्तारं क्रोशान्त्यः करुणस्वनाः तासां रुदितशब्देन वानरीणां वनान्तरे वनानि गिरयश्चैव विक्रोशन्तीव सर्वतः पुलिने गिरिनद्यास्तु विविक्ते जलसंवृते चितां चक्रुसुबहवो वानरावनचारिणः अवरोप्य ततस्कन्दात् चिविकां वानरोत्तमाः तस्तुरेकान् तमाश्रित्य सर्वे शोकपरायणाः ततस्तारापतिं दृष्ट्वा शिबिकातल शायिनम् आरोप्य अङ्गे शिरस्तस्य विललापसु दुःखिता हा वानर महाराज हा नाथ मम वत्सल हा महार्ह महाबाहो हा मम प्रिय पश्यतां जनं न पश्यसि मम त्वं कस्यात् कस्पाच्चोक पीडितं प्रहृष्टमिह ते वक्त्रं गतासोरपि मानद अस्तात् कसमवर्णं च दृश्यते जीवतो यथा एष त्वां रामरूपेण कालः कर्षति वानर येन स्म विधवा सर्वा कृता एकेषु नारणे इमास्तास्तत राजेन्द्र वानर्यो प्लवगास्तव पादैर्विकृष्टमध्वानमागताः किं न बुध्यसे तवेष्टा ननु चैवेम भार्याश्चन्द्रनिबाननाः इदानीं नेक्षसे कस्मात् सुग्रीवं प्लवगेश्वरः एति एते हि सचिवा राजन्स्तार प्रभृतयस्तव पुरवासि जनश्चापं परिवार्य विषीदति विसर्जयैन सचिवान् यथा पुरमरिन्दम ततः क्रीडामहे सर्वा वनेषु मदनोत्कटाः एवं विलपतीं तारां परिशोक परिवृताम् उत्तापयन्ति स्म तदा वानर्थशोककर्षिताः सुग्रीवेण ततः सार्धं सोङ्गदः पितरं मृदन् चितामारोप्य आरोपयामास शोकेनाभि विप्लुतेन्द्रियः ततोऽग्निं
विधिवद्दत्त्वा सोपसव्यं चकारः वितरं दीर्घमध्वानं प्रस्थितं व्याकुलेन्द्रियः संस्कृत्य वालिनं तं तु विधिवत् प्लवगर्षभाः आजग्मुरुदकं कर्तुं नदीं शुभत जलां शिवां ततस्ते सहितास्तत्र अङ्गदं स्थाप्य शाग्रतः सुग्रीवतारा सहिताः शिशिचुर्वानरा जलं सुग्रीवेणेव दीनेन दीनो भूत्वा महाबलः समानशोककाकुत्स्थः प्रेतकार्याण्यकारयत् ततो तत्तं वालिनमग्रय पौरुषं प्रकाशमिक्ष्वाकुवरेषु नाहतं प्रदीप्य दीप्ताग्निसमौजसं तदा सलक्ष्मणं राम सुपेयि वान् हरि सप्रदीप्य दीप्ताग्निज स मौजसं तदा सलक्ष्मणं राम सुपेयित्वान् हरिः इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये किष्किन्धाकाण्डे पञ्चविंशः सर्गः।